எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம் வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. अथ पञ्चमाष्टके पञ्चमोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। यदद्य सूर्यप्रभाः प्रभोणागाः अनागा उद्यन्मित्राय उद्यन्नित्युदयन् मित्राय वरुणाय सत्यमिति सत्यम् वयन्दे देवत्रादिते देवत्रेति देवत्रा अदिते स्याम तव प्रियासो अर्यमन् गृणन्त इति गृणन्ताः एषस्यः समित्रावरुणा मित्रावरुणा नृचक्षाः उभे नृचक्षा इति नृचक्षाः उभे उभे यत्युभे उरेति यदि सूर्याः सूर्यो अभिज्मन् विश्वस्य स्थातुर्जगातः जगातश्च गोपाः ऋजुमर्ते एषु वृजिना च पश्यन्निति पश्यन् अयुक्त हरिताः हरितः सधस्थादिति सधस्थात् यीं वहन्ति सूर्यं घृताजीः धामानि मित्रावरुणा युवाकुः संयः यूथेव जनीमानि यूथेवेति यूथा इव जनीमानि चष्टे इति चष्टे वां वृक्षासो मधुमन्तो अस्तुः मधुमन्त इति मधुमन्तः अस्तुरासूर्याः सूर्यो अर्हच्छुक्रमर्णाः अर्ण इत्यर्णाः यस्मा आदित्या अध्वानो रदन्ति मित्रो अर्यमा वरुणः सजोषा इति सजोषाः इमे चेतारो अनुहृतस्य भूरेर्मित्रः मित्रो अर्यमा वरुणो हि सन्ति इमऋतस्य वावृधुर्देववृधुः दुरोणे शक्मासः पुत्रा अदितेरदब्धाः इत्यदब्धाः इमे मित्रो वरुणो दूळभासो चेतसं दुर्दभास इति दुर्दभासः अचेतसंचिदयन्ति दक्षैरिति दक्षैः अभिक्रतुम् सुचेतासं
सुचेतासं वदन्तः सुचेतासपिति सुचेतासं वदन्तः स्थिरः स्थिरश्चेत् चिदम्हाः अम्हः सुपथा नयन्ति सुपथेति सुपथा नयन्तीति नयन्ति इमे दिवः दिवो अनीमिषा पृथिव्याः अनीमिषेत्यनिमिषा पृथिव्याश्चिगित्वांसाः चिगित्वांसो अचेतसं नयन्ति नयन्तीति नयन्ति प्रव्राजे चेत् प्रव्राजयति प्रव्राजे चिन्नद्याः नद्यो गाधमस्ति अस्ति पारन्नाः नो अस्य विष्मितस्य पर्षन्निति पर्षन् यद्गोपावहत् गोपावदतीतिः अदितिः शर्मा भद्रम् मित्रो यच्छन्ति वरुणः सुदासे सुदासयुते सुदासे तस्मिन्नादोकम् तोकम् तनायम् दधानाः मा कर्म देवहेळहनम् तुरासः देवहेळानमिति देवहेळानम् तुरास इति तुरासः वेदिम् होत्राभिर्यजेत यजेतरिपाः काश्चित् चिद्वर्णधृताः वर्णधृतः सः वरुणधृतजते वरुणधृताः सजति सः द्वेषोऽभिरर्यमा द्वेषोऽभिरिति द्वेषाभिः अर्यमा वृणत्तोरुम् सुदासे वृषणो सुदासयुते सुदासे वृषणावलोकम् ऊङ्गित्यो लोकमिति लोकम् स्वस्वच्छिद्धिसमृतिस्त्वेषी समृतिरिति साम्प्रतिः द्वेष्य येषामभीच्येन सहसा सहन्त इति सहन्ते युष्मद्भिया वृषणो रेजमाना दक्षस्य चित् चिन्महिना मृळता नः नजतिहिनः यो ब्रह्माणे सुमतिमायजाते सुमतिमिति सुमतिम् आयजाते वाजस्य यजाते वाजस्य सादौ परमस्य राय इति राजः सीक्षन्दमन्यम् मघवानो अर्यः मघवानयते मघवानः अर्य क्षयाय चक्रिरे सुधात्विति सुधातु यन्दे एवा पुरोहितिर्युवभ्यामिति पुरोहितिः युवभ्यामिति युवाभ्याम् यज्ञेषु मित्रावरुणावकारी अकारीत्यकारी विश्वाणि दुर्गाभिः वृतम् दुर्गेति दुहोगा विवृतम् तिरोणाः नो यूयम् वा आतस्वस्तिभिः सदा आनः उद्वा चक्षुर्वरुणसुप्रति एकम् देवयोः सुप्रते एकमिति सुप्रते एकम् देवयोरेति येति सूर्यः सदन्वान् अभियः यो विश्वा भुवानानि चष्टे सः समन्यम् मर्त्येष्वाचीकेत चिकेतेति चिकेत प्रभा वांसः समित्रावरुणौ मित्रावरुणावृता वा विप्राः ऋतवेद्युता विप्रो मन्मानि दीर्घश्रुति यर्तीति यस्य ब्रह्माणि सुक्रतो सुक्रतो इति सुक्रतो अवाथ आयत् यत्कृत्वा न शरदः प्रणैथे इति प्रणैथे मित्रावरुणा पृथिव्याः प्रदिवः दिवर्श्वात् बृहतः सुदानो इति सुदानो स्पशो दधाथे ओषाधीषु दधाथे इति दधाथे ओषाधीषु विक्ष्वधाक् पृथग्यतः
यतो अनीमिषम् अनीमिषम् रक्षमाणा अनीमिषमित्यनिमिषम् रक्षमाणेति रक्षमाणा शंसा मित्रस्य मित्रस्य वरुणस्य वरुणस्य धाम धाम शुष्माः शुष्मो रोदासी रोदासी बग्बधे रोदासी इति रोदासी बग्बधे महित्वा महित्वेति महित्वा अयन्मासा आह मासा अयज्जुनाम् अयज्जुनामवीरा आह अवीराः प्रयज्ञमन्वा यज्ञमन्वा वृजनम् यज्ञमन्मेति यज्ञमन्वा वृजनम् तिराते तिरात इति तिराते अमो ओरा विश्वा विश्वा वृषणो वृषणा विमाः इमा वान्न न यासु यासु चित्रम् चित्रम् ददृशे ददृशेन न यक्षम् यक्षमिति यक्षम् गृहः सदन्ते सदन्ते अनृता अनृता जनानाम् जनानान्न न वान्निन्द्यानि निन्द्यान्यचिते अचिते अभूवन् अभूवन्नित्यभूवन् समूहवाम् ओङ्गित्यो वां यज्ञम् यज्ञम् माहजम् महजम् नमोभिः नमोभिर्हुवे नमोभिर्दि नमाभिः हुवे वां मित्रावरुणा मित्रावरुणा सबाधाः सबाधजते स बाधाः वां मन्माणि मन्माण्यजसे रचसे नवानि नवानि कृतानि कृतानि ब्रह्म ब्रह्मजुषन् जुषन्निमानि इमानि तीमानि यन्दे एव पुरोहितर्युभभ्यः यज्ञेषु मित्रावरुणावकारी विश्वानि दुर्गावे प्रतन्तिरोणो यूयम् वा आदस्वस्तिभिः सदा आनः उत्सूर्याः सूर्यो बृहत् बृहदर्चींषि अर्चींषि श्रेत् अश्रेत् पुरुविश्वा विश्वा जनीम मानुषाणाम् मानुषाणामिति मानुषाणाम् सबो दिपा दिपा तादृशे तदृशे रोचमानः रोचमानः कृत्वा कृत्वा गतः गतः सुगृहतः सुगृहतः कर्तृभिः सुगृहत इति सुगृहतः कर्तृभिर्भूत् कर्तृभिरिति कर्तृभिः भूदिति भूत् सूर्य सूर्यप्रति प्रति पुरः पुरोणाः नवुत् उद्गाः गायेभिः येभिः स्तोमेभिर्दशेभिः यदशेभिरेवैः ये वैरित्येवैः प्रणाः नो मित्राय मित्राय वरुणाय वोचः वोचो न आगसः अनागसो अर्यम्ने अर्यम्ने अग्नये अग्नये च चेति च विनाः न सहस्रम् सहस्रम् सुरुधाः सुरुधो रुदन्तो रुदन्वृदावानः रुदावानो वरुणः रुदवानगित्रदावानः वरुणो मित्रः मित्रो अग्निः अग्निरित्यग्निः यच्छन्तु चन्द्रा उपमन्नो अर्कमानाः नः कामम् कामम् पूपुरन्तु पूपुरन्तु स्तवानाः स्तवाना इति स्तवानाः द्यावा भूमि अदिते द्यावा भूमि इति द्यावा भूमि अदिते त्रासीथाम् त्रासीथान्नः नो ये वाञ्जज्ञः यज्ञः सुजनीमानः सुजनीमानऋष्वे सुजनीमानकृते सुजनीमानः ऋष्वे इत्यृष्वे माहेळे हेळे भूम भूमवरुणस्य वरुणस्य वायोः वायोर्मा मा मित्रस्य मित्रस्य प्रियतामस्य प्रियतामस्य नृणाम् प्रियतामस्येति प्रियतामस्य नृणामिति नृणाम् प्रबाहवा बाहवा सुसृतम् सुसृतम् जीवसे जीवसे नः न आनाः आनाः नो गव्योतिमुक्षतम् उक्षतम् घृतेन घृतेनेति घृतेन आनाः नो जने जने श्रवयतम् श्रवयतम् युवानाः युवानाः श्रुतम् श्रुतम् मे मित्रावरुणाः मित्रावरुणाः हवा हवेमा इमे धीमा नो मित्रः मित्रो वरुणः वरुणो अर्यमा अर्यमानाः नस्मने मने तोकाय तोकाय वरीवः वरीवो रथन्तो रथन्ति रथन्तो सुगानाः सुगेति सुगा नो विश्वा विश्वा सुपथानि सुपथानि सन्तो सुपथानीति सुपथानि सन्तु यूयम् वा आदस्वस्तिभिः सदा आनः उद्वेति ओङ्गित्यो येति सुभगाः सुभगो विश्वचक्षाः सुभग इति सुभगाः
विश्वचक्षाः साधारणः विश्वचक्षा इति विश्वचक्षाः साधारणः सूर्यः सूर्यो मानुषाणामिति मानुषाणाम् चक्षुर्मित्रस्य मित्रस्य वरुणस्य देवः देवश्चर्मे एव यः चर्मे वेद चर्म इव यः समविव्यक्तमांसि समविव्यक्ते साम् अविव्यक् तमांसि तमांसि उद्वेति प्रसविता जनानाम् प्रसवितेति प्रसविता जनानाम् महान् केतुरर्णवः अर्णवः सूर्यस्य समानम् चक्रम् पर्याविवृत्सन् यदि पर्याविवृत्सन् एदशो वहाति धूर्षु युक्तः धोस्विति धोहस्सु युक्त इति युक्तः विभ्राजमान उषसाम् विभ्राजमान इति विभ्राजमानः उषसाम् उपस्थाद् रेभैः उपस्थादित्युपस्थाद् रेभैरुदेति येत्यनुमद्यमानः अनुमद्यमान इत्यनुमद्यमानः येष मे देवः सविता चच्छन्दयः यः समानम् न प्रमिनाति प्रमिनातीति प्रमिनाति धामेति धाम दिवो रुक्मः उरुचक्षाः उरुचक्षा इत्युरुचक्षाः उदेति येति दूरे अर्थः सरणीः दूरे अर्थ इति दूरे अर्थः तरणिर्भ्राजमानः भ्राजमान इति भ्राजमानः नूनम् जनाः सूर्येण प्रसूता प्रसूता इति प्रसूताः अयन्नर्थानि कृणवन्नपांसि अपांसीत्यपांसि यत्र चक्रुरमृताः गातुमस्मै श्येनो न दीयन्तनो अन्वेति येति बाधाः पाथ इति बाधाः पतिः वां सूरे सूर उदीते विधेम उदीत इत्युदीते विधेम नमोभिर्मित्रावरुणाभिर्दिनमाभिः मित्रावरुणोत उत हव्यैरिति हव्यैः नो मित्रो वरुणो अर्यमाणस्मने एतोकाय परीवो दधन्तो सुगानो विश्वा आतपथा ददन्तु यूयम् वा आदस्वस्तिभिः सदानः दिवीक्षयन्ता रजासः पृथिव्याम् प्रवाम् वाङ्घृतस्य निर्निजो निर्निज इति निजाः उदीरन्निति तदीरन् हव्यन्नाः नो मित्रो अर्यमा सुजातो सुजात इति सुजातः राजा सुक्षत्रो वरुणः सुक्षत्र इति सुक्षत्रः वरुणो जुषन्ते राजाना महरतस्य गोपा सिन्धोपदे क्षत्रिया सिन्धोपदे इति सिन्धोपदे क्षत्रिया अर्वागित्यर्वाक् विला अन्नः नो मित्रावरुणोत उत वृष्टिमवादिवः दिव इन्वदम् जीरदानो इति जीरदानो मित्रस्तन्नो वरुणो देवो अर्यः प्रसाधिष्ठेभिः पथिभिर्नयन्दो पथिभिर्दे पथिभिः नयन्विते नयन्दो प्रवद्यथा यथा आनः न आदरिः हरिः सुदासा इषा सुदासजति सुदासे इषा मदेम सह देवगोपाः देवगोपा इति देवगोपाः यो वाङ्गर्तम् मनसा तक्षादेतमूर्ध्वाम् धीतिम् कृणवद्धारजात् धारयच्च चेति च उक्षेथाम् मित्रावरुणा घृतेन राजाना सुक्षितेः तर्पयेथाम् सुक्षितेरिति सुक्षितेः
तर्पयेथामिति तर्पयेथाम् एष स्तोमाः स्तोमो वरुण वरुणमित्र मित्रतुभ्यम् तुभ्यम् सोमाः सोमः शुक्रः शुक्रो न वायवे वायवे एजामि अजामीत्यजामि अविष्टम् धियो जगृतम् पुरन्धीर्यूयम् वादस्वस्तिभिः सदा नः प्रतीवाम् सूर उदीते सूक्तैर्मित्रम् सूक्तैरिते सूक्तैः मित्रम् हुवे हुवे वरुणम् वरुणम् भूतदक्षम् भूतदक्षमिति भूतदक्षम् यजो सूर्यम् असुर्या अमक्षीतम् अक्षीतम् ज्येष्ठम् ज्येष्ठम् विश्वस्य विश्वस्य यामन्नाचिता आचिता आजिगत्नो आचितेत्याचिता जिगत्विते जिगत्नो ताहि देवानामसूरा असूरातौ तावर्या अर्याता तानाः नः क्षितीः क्षितेः कारदम् करदमूर्जयन्तेः ऊर्जयन्तेरित्योर्जयन्तेः अस्यामा मित्रावरुणा मित्रावरुणा वयम् वयम् वाम् द्यावा च यत्र पीपयन्नः अहा च चेति च ता भूरिपाशौ भूरिपाशामृतस्य भूरिपाशाविति भूरिपाशौ अनृतस्य सेतो दुरत्येतो सेतो इति सेतो दुरत्येतो रिपवे दुरत्येतो इति अत्येतो रिपवे मर्त्यायेति मर्त्याय ऋतस्य मित्रावरुणा मित्रावरुणा पथा वामपः अपो न नावा दुरिता दुरिता तारेम दुरितेति दुहिता तरेमेति तरेम आनाः नो मित्रावरुणा हव्यदृष्टिम् घृतैः हव्यदृष्टिमिति हव्यदृष्टिम् घृतैर्गव्योतिमुक्षतम् मुक्षतमिलाभिः इलाभिरितिलाभिः वामत्र वरमाजनाय आजनाय जनाय प्रणीतमुद्नः उद्नो दिव्यस्य चारोरितिचारोः एष स्तोमो वरुणमित्रतुभ्यम् सोमः शुक्रो न वायवे एजामि अविष्टम् धियो जगतम् पुरन्धीर्यूयम् वादस्वस्तिभिः सदा नः मित्रजोर्वरुणजोः स्तोमाः स्तोमो नः न जेतो एत शोष्याः अयते शोष्याः नमस्वान्तु विजातयोर्जातयोः या धारयन्त देवाः सुदक्षा दक्षापितरा सुदक्षेति दक्षापितरे दक्षपितरा सूर्या आय प्रमाहसेति प्रामाहसा तानाः न स्तिपा तानूपा स्तिपेति स्तिपा तनोपा वरुण तनोपेति तनोपा वरुण जरितॄणामिति जरितॄणाम् मित्र साधजातम् धियाः धियाः यदद्य सूर उदिते नागाः उदितयत्युदीते अनागा मित्रः मित्रो अर्यमेत्यर्यमा सुवादी सविता भगाः भग इति भगाः सुप्रावीरस्तु सुप्रावीरति सुप्रावीः अस्तु सः क्षयः प्रणो नु यामन् सुदानव इति सुदानवः येनाः नो अम्हाः अम्हो अधिविप्राति उत स्वराजाः स्वराजो अदितिः स्वराजगति स्वराजाः अदितिरदब्धस्य व्रतस्य ये महो राजा आन ईशते इति ईशते प्रतीवान् सूर उदीते मित्रम् गृणीषे वरुणमिति वरुणम् अर्यमणम् ऋषादासमिति ऋषादासम् राजा हिरण्यजा मतिः हिरण्यजेति हिरण्यया मतिरिजम् इयमावृकाय अवृकाय शबासे इति शबासे इयम् विप्रा मेधसा आतये मेधसा आतज इति मेधा सा आतजे
ते स्याम स्यामदेव देववरुण वरुणते ते मित्रसूरिभिः सूरिभिः सह सूरिभिर्ते सूरिभिः सहेति सह ईशं स्वाहा स्वश्च स्वा अरिति स्वाहा च धीमहि धीमहीति धीमहि बहवः सूरः चक्षसः सूरचक्षसोऽग्निजिह्वाः सूरचक्षस इति सूरचक्षसः अग्निजिह्वाऋतावृथाः अग्निजिह्वा इत्यग्निजिह्वाः ऋतवृथ इत्यृतावृथाः त्रीणि ये मुः ये मरुविदथानि विदथानि धीतिभिः धीतिभिर्विश्वानि धीतिभिरिति धीतिभिः विश्वानि परीभूतिभिः परीभूतिभिरिति परीभूतिभिः वीये ये ददुः शरदम् मासमात् आदहाः अहर्यज्ञम् यज्ञमक्तुम् चात् आदृचम् ऋतमित्रचम् अनाप्यम् वरुणो मित्रः मित्रो अर्यमा क्षत्रम् राजानः राजा आन आशतेत्य आशत तद्वाः वो अद्य मनामहे सूक्तैः सूरे सूक्तैरिति सूक्तैः सूर उदिहिते उदितजत्युत इहिते यदोहाते वरुणो मित्रः मित्रो अर्यमा यूयमृतस्य रथ्यः रथ्य इति रथ्यः ऋतावान ऋतजाताः ऋतवानयित्रतावानः ऋतजाताः ऋतदाताजित्रताः ऋतावृथो घोरासाः ऋतवृथयित्रतावृथाः घोरासो अनृतद्विषाः अनृतद्विषयित्यनृताद्विषाः तेषा अम्बः सुम्ने सुच्छर्दिष्टः मे नरः सुच्छर्दिस्तामजिते सुच्छर्दिः तः मे नरस्याम ये च सूरजाः सूरय इति सूरजाः उरुच्यत् दर्शतम् वपुर्दिवः दिवयेति येति प्रतिह्वरे इति प्रतिह्वरे यदि ईमाशुः आशुर्वहाति देवः देव एताशो विश्वस्मै चक्षासे अरमित्यरम् शीर्ष्णो जगातः शीर्ष्णगिति शीर्ष्णः जगातस्तस्थुषाः तस्थुषस्पतिम् समजा विश्वमारजाः रज इति रजाः सप्तस्वसारः सुरारः सुविताय सूर्यम् वहन्ति हरिताः हरितो रथे रथ इति रथे तच्चक्षुः चक्षुर्देवहीतम् शुक्रम् देवहीतमिति देवाहीतम् शुक्रमुच्चरहत् पश्येम शरदाः शरदः शतम् जीवेम शरदाः शरदः शतमिति शतम् काव्येभिरदाभ्यायातम् यातम् वरुणद्युमत् मित्रश्च सोमः पीतये इति सोमः पीतये दिवो धामाभिर्वरुणिति धामभिः वरुणमित्रः मित्रश्च आयातम् यातमद्रुहा पिबातम् सोममादुजी इत्यादुजी आयातम् यातम् मित्रावरुणाजुषाणौ जुषानावाहूतिम् आहूतिम् नरा आहूतिमित्याहूतिम् नरेति नरा पादम् सोमामृतावृथा प्रतीवा वामृथम् रथम् नृपते नृपते इति नृपते जरध्यये हविष्माता मनासा यज्ञजेनेति यज्ञजेन यो वान्दूतः दूतो न धिष्ण्यावजीगः अजीगरच्छ अच्छा आसूनुः सूनुर्न पितरा विवक्मीति विवक्मी असो अच्छग्निः अग्निः समिधानः समिधानो अस्मे समिधान इति संविधानः अस्मे अस्मे इत्यस्मे उपो अदश्रन् उपो इत्युपो अदश्रन्तमासः
तमहतश्चित् चिदन्ता आह अन्ता इत्यन्ता आह अचेति केतुः केतुरुषसाः उषसः पुरस्तात् श्रिये दिवः दिवो दोहितुः दुहितुर्जायमानः जायमानः अभिवा नूनमश्विना सुहोता स्तोमैः सुहोतेति सुहोता स्तोमैः सुशक्तिना सत्या सुशक्ति नासत्या विभक्वानिति विभक्वान् पूर्वेभिर्जातम् पत्याभिरर्वाक् स्वर्विदा वसुमता स्वर्विदेति स्वविदा वसुमता रथेन वसुमतेति वसुमता रथेनेति रथेन अवोर्वा नूनमश्विना युवाकुर्हुवे यद्वा वां सुते माध्वी वसूजुः माध्वी वसुजरते वसुजुः वां वहन्तु स्थवीरासो अश्वाः पिबाथो अस्मे सुषूता सुषूता मधूनि सुसुतेति सुसूता मधूनीति मधूनि राजीमुदेवा ॐगित्यो देवाश्विना धियं मे अमृद्धाम् सातये कृतं वसूयुमिति वसूयुं विश्वा अविष्टं वाजे वाज आपुरन्धीः पुरन्धीर्ति पुरन्धीः तानः न शक्तं शतीपते इति शतेभिः अविष्टन्धीषु अश्विना नः न आसु प्रजापद्रेताः प्रजापदति प्रजापत् रेतो अह्राजन्नः नो अस्त्वित्यस्तु वान्तोके तनये तू जानाः सुरत्ना आसो देववीतिम् सुरत्ना आस इति सुरत्ना आसः देववीतिम् गमेम देववीतिमिति देववीतिम् गमेमेति गमेम येषस्यः शिवा वां पूर्वगत्वे एव सख्ये पूर्वगत्वे वेदे पूर्वगत्वा इव सख्ये निधिर्हितः निधिरिति निधिः माध्वीरातः माध्वी रातो अस्मे इत्यस्मे अहेणता मनसा यातमर्वाक् अश्नन्ता हव्यम् मानुषेषु भिक्षो एकस्मिन् योगे भरणा समाने परिहि वां सप्त स्रवतो रथाः रथो गादति न वायन्ति सुभ्वो देवयुक्ताः सुभ्वा अयते सोभ्वाः देवयुक्तायते देवयुक्ताः ये वां धोर्षु तरणायः धोस्विते धोहस्व तरणायो वहन्ति असश्चता मगवद्भ्यो हि मगवद्भ्यते मगवद्भ्यः हि भूतं ये राजा मखतेजम् चुनन्ति मखतेजमिति मखतेजम् चुनन्ति प्रये ये बन्धुम् सूनृताभिस्तिरन्ते गव्याः पृञ्छन्तो अश्व्या मघानीति मघानि नूमे हवमाशृणुतम् शृणुतम् युवाना यासिष्टम् वर्तिरश्विनौ विरावत् धत्तम् रत्नानि जरातम् च सूरीन् यूयम् पादस्वस्तिभित्तरादः शुभ्रा यातमश्विना स्वश्वा गिराः स्वश्वेति अश्वा गिरो दस्रा जुषाना युवाकोः
युवाकोरिति युवाकोः हव्यानि च प्रतिभृता वीतम् प्रतिभृते प्रतिभृता वीतम् नाह न जतिहितः प्रवा वामन्धांसि मद्यान्यस्थुः अस्थुररम् गन्तम् हविषो वीतये मे मयतिः मे तिरो अर्यो हवानानि श्रुतन्नाह न जतिहितः प्रवा वामृथाः रथो मनोजवा ईयर्ति मनोजवा इति मनाः जवाः ईयर्तिरः तिरो रजांस्यश्विना शतोतिरिति शता ऊतिः अस्मभ्यम् सूर्यावसो यानः सूर्यावसो इति सूर्यावसो यान इति यानः अयम् अयत् यद्वा वाम् देवया उद्रेः देवयाति देवयाः ऊङ्गित्यो अद्रेरोध्वः ऊर्ध्वो विभक्ति सोमसुद्युवभ्याम् सोमसुदिति सोमसुद युवभ्यामिति युवाभ्याम् वल्गो विप्राः वल्गो इति वल्गो विप्र वव्रतीत हव्यैरिति हव्यैः क्षेत्रम् हयत् यद्वा वाम् भोजानन्नो न्वस्ति आस्तिनि अत्राजे महिष्वन्तम् युजोतमिति योतम् यो वामोमानम् ओमानम् दधाते प्रियः सन्निति सन् उदत्यत् यद्वा वाञ्जुरते अश्विना भूच्यव आनाय प्रतीत्यम् हविर्दयते हविहेते अधियत् यद्वर्पाः वर्पा इत ऊति धत्तः इत ऊति धीरः ऊति धत्त इति धत्सः उदत्यम् भुज्यमश्विना सखा आजो मध्ये जोर्दुरेवासः दुरेवारः दुरेवास इति दुः एव आसः समुद्र इति समुद्रे एम् परिषतरा आवायः यो युवाकुरिति युवाकोः मृगायचित् चिज्जसहमानाय शक्तमुत श्रुतम् शयवे हूयमानेति हूयमाना यावघ्यामपिन्वतमपः अपो न स्तर्यम् चिच्छक्ति शक्त्यश्विना शतेभिः एषस्य कारुर्जारते सूक्तैरग्रे सूक्तैरिति सूक्तैः अग्रे बुधान उषसाम् सुमन्मेति सुमन्मा इषादम् वर्धरघ्या पजोभिर्यूजम्भिः यूजम् वा आदस्वस्तिभिः सदा आनः वामृथाः रथो रोदासी बप्रधानः रोदासी इति रोदहति बप्रधानो हिरण्ययो वृषाभिर्यादो वृषाभिरिति वृषभिः यात्वश्वैः कृतवर्तनिः पविभिः घृतवर्तनिर्दे घृतवर्तनिः पविभिर्जानः पविभिर्दे पवेभिः जान इषाम् ओढा नृपतेः नृपतिर्वाचनी इवान् नृपतिर्दे नृपतेः वाजनी इवानिते वाजनी इवान् स्वप्रधानः अप्रधानो अभि भूमा त्रिबन्धुरो मनहसा त्रिबन्धुर यदि त्रिबन्धुरः मनसा आयातो यादयुक्तः युक्तजते युक्तः विशोजेन येन गच्छाथो देवयन्ते कुत्र देवयन्तेरिति देवयन्तीः कुत्र आचुत् चिद्यामम् यामहमश्विना दधानेति दधान स्वश्वा आयशसा स्वश्वेते अश्वा यशसा आयातम् यादमर्वाग्दस्रा निधिम् मधोमन्तम् निधिमिति निधिम् मधोमन्तम्
मदोमन्तमिति मधुमन्तम् पिबाधयते पिबाधः पिबाम् वाम् रथाः रथो बध्वा बध्वा आयादमानः यादमानोऽन्तान् अन्तान् दिवः दिवोपाधते बाधते वर्तनेभ्याम् वर्तनेभ्यामिति वर्तनेभ्याम् युवो श्रियम् श्रियम् परिजोषा योषाः वृणीत अवृणीत सूराः सूरो दुहिता दुहिता परिदज्ञायामिति परिदज्ञायाम् यद्देवजन्तम् देवजन्तमवातः देवजन्तमिति देवजन्तम् अवाधः श्रुतेभिः परिघ्रंसम् घ्रंसमोमना ओमना वाम् वजः वयो गादतिः गाद योः हस्यः स्यवा वाम् रथिरावस्ते वस्ता उस्राः उस्रारथाः रथो युजानः युजानः पारिजाति परिजाति वर्तिः परिजातीति परिजाति वर्तिरिति वर्तिः तेन नः नश्यम् स्वयोः यो रुषसाः उषसो व्युष्टो व्युष्टोणि व्युष्टाविदिवि उष्टो यश्विना अश्विना वहतम् वहतं यज्ञे यज्ञे अस्मिन्नित्यस्मिन् नरा गौरेव गौरेव विद्युदम् गौरेवेति गौरा इव विद्युदम् दृशाणा विद्युदमिति विद्युदम् दृशाणा अस्माकमद्य अद्य सवहना सवनोप उपजातम् जातपितिः जातम् पुरुत्रा हि पुरुत्रेति पुरुत्रा हिवा वाम् मतिभिः मतिभिर्हवन्ते मधुभिरुदे मदेभिः हवन्ते मा वामन्ये अन्येनि नियमन् यमन् देवयन्ताः देवयन्तयुते देवयन्ताः युवम् भुज्युमवाविद्धम् अवाविद्धम् समुद्रे अवाविद्धमित्यवविद्धम् समुद्र उदो ओहतुः ओहतुरर्नासः अर्नासो अश्रीधानैः अश्रीधानैरित्यश्रीधानैः परत्रभिरश्रमैः परत्रभिर्दे परत्रेभिः अश्रमैरव्यथिभिः अव्यथिभिर्दंसनाभिः अव्यथिभिरित्यव्यथेभिः दंसनाभिरश्विना अश्विना पारयन्ता पारजन्तेति पारजन्त नो मे होमाश्रेणुतं युवानाया शिष्टम् वर्तिरश्विनाविराहवत् धत्तम् रत्नानिजरहतम् च सूरेन् यूयम् वादस्वस्तिभिः सरानः आविश्ववारा विश्ववाराश्विना विश्ववारेति विश्ववारा अश्विना गतम् नः प्रदद तत्स्थानम् स्थानमवाजि अवाजि वाम् पृथिव्यामिति पृथिव्याम् अश्वो न वाजी वाजी शुनपृष्ठः शुनपृष्ठो अस्तात् शुनपृष्ठयुते शुनपृष्ठः अस्तादायत् आयत् यत् सेदथोः सेदथुर्ध्रुवसे ध्रुवसेन न योनिमिति योनिम् सिशक्ति सा सिशक्तिरिसिशक्ति सा वाम् सुमतिः सुमतिश्च निष्ठा सुमतिरिति सुमतिः च निष्ठा अता अपि घर्मः घर्मो मनोषः मनोषो दुरोणे दुरोण इति दुरोणे यो वाम् समुद्रान् सरिताः सरितः पिबर्त्येतग्वा एतग्वासित् एतग्वेत्येतग्वा छिन्न न सुयुजा सुयुजा युजानः सुयुजेति सुयुजा युजानगिति युजानः यानि स्थानान्यश्विना अश्विना दधाते दिवः दधाते इति दधाते दिवो जह्वीषु यह्वीष्वोषाधीषु वोषाधीषु विक्षु विक्ष्विते विक्षु पर्वहतस्य मूर्धनि सदन्तेशम् जनाय दाशुषे वहन्ते दिवहन्त च निष्ठन्ते एवो देवा ओषाधीषु ओषाधीष्वप्सु अप्सु यत् अप्सुत्यपसु यद्योग्याः योग्या अश्नवै ईथे ऋषीणाम् अश्नवै ईथे इत्यश्नवै ईथे ऋषीणामित्यऋषीणाम् पुरोणि रत्ना रुधातौ न्या अस्मे अस्मे इत्यस्मे अणुपूर्वाणि चक्यथुर्युगानीति जुगानि शुश्रुवांस आचित् शुश्रुवांसेति शुश्रुवांस चिदश्विना
अश्विना पुरोणि अभिब्रह्माणि चक्षाथे ऋषीण चक्षाथे इति चक्षाथे ऋषीण प्रजातम् वरमाजनाय अस्मे अस्मे इत्यस्मे वामस्तु सुमतिश्च निष्ठा सुमतिर्दे सुमतिः च निष्ठा यो वाञ्यज्ञः यज्ञो न आसत्या हविष्मान् कृतब्रह्मा समर्याः कृतब्रह्मेति कृतब्रह्मा समर्यो ओ भवाति समर्या अयते समर्याः भवादेति भवाति प्रजातम् वरमावसिष्ठमिमा ब्रह्माण्यर्चन्ते युवभ्यामिति युवाभ्याम् इयम् मनीषा इयमश्विना गीरिमाम् सुभृक्तिम् सुभृक्तिमिति सुभृक्तिम् वृषणा जुषेथामिति जुषेथा इमा ब्रह्माणि युवजोनीति युवयोनि अग्मन् यूयम् पात स्वस्तिभिः सदा नः अपस्वसोः ऋषसाः उषसो नग्जीहीते ऋणक्ति कृष्णीरारुषाय बन्धामिति बन्धाम् अश्वामघा गोमाघा अश्वामघेत्यश्वमघा गोमाघा गोमघेति गोमाघा वाम् हुवेमदिवा नक्वम् शरोमस्मद्योतमिति योतम् उपायातम् दाशुषेमित्योपायातम् दाशुषे मर्त्याय रथेन वाममश्विना वहन्तेति वहन्ता अनीरापमीवाम् दिवा नक्तम् माध्वी त्रासीथाम् इति माध्वी त्रासीथान्नः नजतिहितः वाम् रथमवमस्याम् व्यष्टौ सुम्नायवाः ज्येष्ठाविदिवे अष्टौ सुम्नायवो वृषाणः सुम्नजवजते सुम्नायवाः वृषाणो वर्तयन्तु स्यूमागभस्तिमिति स्यूमागभस्तिम् ऋतजग्भिरश्वैः अश्विना वसोमन्तम् वसोमन्तमिति वसोमन्तम् वहेथामिति वहेथाम् यो वाम् रथाः रथो नृपते अस्ति अस्ति वोल्हा त्रिबन्धुरो वसोमान् इति त्रिबन्धुरः वसोमा उसृजामा वसोमानिति वसोमान् उसृजामेत्युस्रजाम आनाः न येना न नासत्योपजातम् जातमभिजत् यद्वा वाम् विश्वप्स्न्यो जिगाति विश्वप्स्न्य इति विश्वप्स्न्याः जिगादेति जिगाति युवम् चिवानम् जरसो अमुमुक्तम् निपेदवा ऊहुतुराशुमश्वम् निरम्हासः अम्हासस्तमासः स्पर्तमत्रिम् अत्रिन्नि निजा जाहुषम् शिथिरे धातमन्तः अन्तरित्यन्तः इयम् मानीषा इयमश्विना गीरिमाम् सुवृत्तिम् बृहशनाजुषेथा इमा ब्रह्माणि युवयोन्यग्मन्योजम् पातस्वस्तिभिः सदानः गोमहता नासत्या गोमतेति गोमहता आसत्या रथेनाश्वावता पुरुश्चन्द्रेण अश्वावतेत्यश्वपता पुरुश्चन्द्रेण जातम् पुरुचन्द्रेणेति पुरुचन्द्रेण जातमिति जातम् वाम् विश्वा नियुताः नियुतः सतन्द्रे नियुतयते नियुताः सतन्द्रे स्पार्हया श्रिया तन्वा शुभाना शुभानेति शुभाना आनाः नो देवेभिः
देवेभिरुप उपहजातम् यातमर्वाक् अर्वाक् सजोषहसा नासत्या सजोषसेति सजोषहसा नासत्या रथेन रथेन युवोर्हि हिनाः नः सख्या पित्र्याणि समानो बन्धोरुत उत तस्यः वित्तमिति वित्तम् पुदुस्तोमा आसः ॐगित्यो स्तोमा आसो अश्विनो अबुध्रन् जामि ब्रह्माण्युषसाः उषसश्च देवीः आविव आसन् आसन्नित्या विव आसन् रोदासि रोदासि इति रोदासि धिष्ण्ये इति धिष्ण्ये इमे इति इमे अच्छा विप्राः विप्रो नासत्या विभक्ते विभक्ते विच चेत् यदुच्छन्ति अश्विना उषासाः उषस इत्युषसाः वां ब्रह्माणि कारवो भरन्त चितिः भरन्ते ऊर्ध्वम् भाणुम् साविदा देवो अश्रेत् बृहदग्नयाः अग्नयः समिधा आचरन्ते समिधेते साम्यधा चरन्त चितिः चरन्ते पश्चादान्नासत्या पुरस्तादाश्विना यातमधरात् रक्तादित्यरक्तात् आविश्वताः पाञ्चजन्येन राजा पाञ्चजन्येनेति पाञ्चजन्येन राजा यूयम् पात स्वस्तिभिः सदा आनः अत आरिष्मतमासस्पारमस्य प्रतिस्तोमम् देवयन्तो दधा आनाः देवयन्तगते देवयन्ताः दधा आना इति दधा आनाः पुरुतं स आपुरुतमा पुरुतं सेते पुरुतं सा पुरुतमा पुराजा पुरुतमेते पुरुतमा पुराजामर्त्या पुराजेते पुराजा अमर्त्या हवते अश्विनागीः गीर्दिगेः न्यप्रियः ओङ्गेत्यो प्रियो मनोषः सादि होता नासत्यायः यो यजहते वन्दहते च चेति च अश्नीतम् मध्वो अश्विना उपाक आवाम् वां वोचे विदथे एषु प्रयस्वानिति प्रयस्वान् अहेम यज्ञम् पथामूराणाः पुराणा इमाम् सुवृत्तिम् सुवृत्तिमिति सुवृत्तिम् वृषणा जुषेथामिति जुषेथाम् सृष्टिवेव प्रेषितः सृष्टिवा इव प्रेषितो वा प्रेषित इति प्राईशितः वामबोधि स्तोमैर्जरामानो वसिष्ठ इति वसिष्ठः उपत्या वह्निः गमतः वह्निः इति वह्निः गमतो विषन्नः नो रक्षोहना संभृता रक्षोहनेति रक्षोहना संभृता वीलुपाणि संभृतेति संभृता वीलुपाणि इति वीलुपाणि अन्धांसि अग्मतमत्सराणि मानाः नो मर्धिष्ठमागतम् गतम् शिवेनेति शिवेन आपश्चादान्नासत्या पुरस्तादाश्विना यातमधरात् दत्तात् आविश्वतः पाञ्चजन्येन राजा यूयम् पात स्वस्तिभिः सदा आनः इमा उवान्दिविष्टय उस्राः वन्दे अश्विनेत्यश्विना अयम् वामह्वे वासे शजीवसो शजीवसो इति शजीवसो विषम् विषमिति विषम् हि गच्छात इति गच्छातः युवम् चित्रम् ददथुर्भोजानम् नरा चोदे एथाम् सोनृता
सोनृता आपतजति सोनृता आपते अर्वाग्रथम् रथम् समानसा समानसानि समानसे दिशा मानसा नियच्छतम् यच्छतम् पिबादम् सौम्यम् मधो आयातम् उपाभूषतम् भूषतम् मध्वाः पिबतमश्विना अश्विनेत्यश्विना दुग्धम् पयो वृषणा जेन्यावसो इति जेन्यावसो मानो वर्धिष्ठमागातम् अश्वासो ये वामुपादाशुषाः दाशुषो गृहम् युवाम् दीयन्ति बिभ्रात इति बिभ्रातः मक्षुयुभिर्ते मक्षुयोभिः नरा हयेभिरश्विना अश्विना देव देवायातमस्मयो इत्यस्मयो अधा आह हयन्ताः यन्तो अश्विना पृक्षाः सदन्त सूरज इति सूरजाः तायम् सतः यम् सतो मघवद्भ्यो ध्रुवम् मघवद्भ्य इति मघवाद्भ्यः ध्रुवम् यशः छर्दिरस्मभ्यम् नासत्येति नासत्या प्राये ये ययुरावृकासाः अवृकासो रथा आयव नृपाताराः रथा आयवेति रथा आह इव नृपातारो नृपातारयति नृपाताराः जनानामिति जनानाम् उत स्वेन शवासा शूशुवुर्नराः नरा उत क्षीयन्ति सुक्षितिमिति सुक्षितिम् यो उषा आवः आवो दिविजाः ऋतेन दिविजा इति दिविजाः ऋतेन आविष्कृण्वाना माहिमानम् आविष्कृण्वानेत्याभिः कृण्वाना महिमानमागात् अगादित्यागात् अभद्रुहाः द्रुहस्तमाः तमा आवः अदृष्टमङ्गीरस्तमा अङ्गीरस्तमा पाथ्याः अङ्गीरस्तमेत्यङ्गीरः तमा पाथ्या अजीगः अजीगरित्याजीगः महेनाः नो अद्य सुविताय बोध्युषाः उषो महे सौभागाय प्रयन्धे यन्धे चित्रम् रयम् यशसम् देह्यस्मे अस्मे देवी अस्मे इत्यस्मे देवि मर्ते एषु मानुषे श्रवस्युमिति श्रवस्युम् ये भानवो दर्शदायाश्चित्राः चित्रा उषसो अमृता आस आगोः अगुरित्यागुः जनयन्तो दैव्यानि व्रतान्या आपृणन्तो अन्तरिक्षा आपृणन्त इत्या आपृणन्ताः अन्तरिक्षावि व्यस्तुः अस्तुरित्यस्तुः एषा स्यायुजाना परागात् पञ्चक्षितेः परे सद्यः सत्यो जिगाति अभिपश्यन्ति वयुना अभिपश्यन्तीत्याभिपश्यन्ति वयुना जनानाम् दिवो दुहिता भुवानस्य पत्नी वाजिनी एव ते सूर्यस्य वाजिनी एव ते वाजिनी एव ते सूर्यस्य योषा चित्रामाघा राजः चित्रमघेते चित्रामाघा राज ईशे वसोनामिति वसोहुताम् ऋषिष्टुता जरयन्ति त्रिषिस्तुता जरयन्ति मघोन्युषाः उषा उच्यते वह्नेभिर्गृणाभिरितवह्निभिः गृणानेति गृणाना प्रतिद्युतानामारुषासाः अरुषासो अश्वाश्चित्राः चित्रा अदृश्रन् उषसम् वहन्त इति वहन्तः याति शुभ्रा विश्वपिषा रथेन विश्वपिषेति विश्वपिषा रथेन तथा आदि रत्नम् विधते
विधते जनाय जनायेति जनाय सत्या सत्येभिः सत्येभिर्महते महते महद्भिः महद्भिर्देवे महद्भिर्दे महद्भिः देवे देवेभिः देवेभिर्यजता यजता यजत्रैः यजत्रैरिति यजत्रैः रुजदृढानि दृढानि ददहत् ददादुश्रियाणाम् उश्रियाणाम् प्रति गावाः गावा उषसम् वापशन्त वावशन्तेति वावशन्त नूनाः नो गोमहत् गोमद्वीरवत् गोमदति गोमहत् वीरवद्धेः वीरवदते वीरावत् देहि रत्नमुषाः उषो अश्वावत् पुरुभोजाः अश्वावदित्यश्ववत् पुरुभोजो अस्मे पुरुभोजयते पुरुभोजाः अस्मे जित्यस्मे मानाः नो बर्हिः पुरुषता निदेकाः करयोऽयम् वादस्वस्तिभिः सदा नः पुरुज्योतिः ओङ्गत्यो ज्योतिरमृतम् विश्वजन्यम् विश्वानारः विश्वजन्यमिति विश्वजन्यम् विश्वानारः सविता देवः देवो अश्रेदित्यश्रेत् क्रत्वा अदनिष्टचक्षुः चक्षुराविः आविरागः भुवानम् विश्वामुषाः उषायुत्युषाः प्रमे मे बन्धाः देवजानाः देवजाना इति देवजानाः अवदश्रन्नमर्धन्तः अमर्थन्तो वसुभिरिष्कृतासः वसुभिर्दिवसुभिः इष्कृतास इति इष्कृतासः अभूतकेतुः ऊङ्गित्यो केतुरुषसाः उषसः पुरस्तात् प्रतीच्यागात् अगादधि हर्म्येभ्यः इति हर्म्येभ्यः तानीत् इदः आनि बहुलान्य आसन् या प्राचीनमुदीहिता उदिता सूर्यस्य उदितेत्युदिता सूर्यस्य यतः परे जार इवाचरन्ति जार इवेति जारः इव आचरन्त्युषाः आचरन्तीत्याचरन्ति उषो ददृक्षेण न पुनः पुनर्यतीव यतीवेति यति इव यद्देवानाम् सधमादा आसन् सधमादकृते सधमादाः आसन् ऋतावानः कवयः ऋतवानयत्ऋतावानः कवयः पूर्व्यास इति पूर्व्यासाः गूढम् ज्योतिः पितराः पितरो अविन्दन् सत्यमन्त्रा अजनयन् सत्यमन्त्रा इति सत्यमन्त्राः अतनजन्नुशासम् उषसमित्युषसम् समान ऊर्वे अधिसङ्गादासः सङ्गादासः सङ्गादास इति सङ्गादासः सञ्जानते जानते न जातन्ते यतन्ते मिथस्ते तयदिते ते देवानान्न न मिनन्ति व्रतान्यमर्थन्तः अमर्धन्तो वसुभिर्यादहमानाः वसुभिरिति वसुभिः यादहमाना इति यादहमानाः प्रदित्वा स्तोमैरीळते वसिष्ठाः उषर्बुधः सुभगे इत्योषः बुधाः सुभगे दुष्टुवांसाः सुभगयते सुभगे दुस्तुवांसयते दुस्तुवांसाः गवान्नेत्री वाजापत्नीनः पत्नी न उच्छोषाः उषः सुजाते प्रथमा सुजातयते सुजाते प्रथमा जरस्वेति जरस्व येषा नेत्री राधासः सूनृतानामुषाः उषा उच्छन्ति रिभ्यते वसिष्ठैरिति वसिष्ठैः दीर्घश्रुतम् रजिम् दीर्घश्रुतपिते दीर्घश्रुतम् अस्मे अस्मे इत्यस्मे यूयम् वा आदस्वस्तिभिः सदा आनः
उपो रुडुजे उपो इत्युपो रुडुजे युवतिः युवतिर्न न जोषा योषा विश्वं विश्वं जीवं जीवं प्रसुवन्ति प्रसुवन्ति चरायै प्रसुवन्तीति प्रसुवन्ती चराया इति चरायै अभूदग्निः अग्निः समिधे समिधे मानुषाणां समिधयुते संयुधे मानुषा नामकाः अगर्ज्योतिः ज्योतिर्बाधमाना बाधमाना तमांसि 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 विश्वं प्रतीचे प्रतीचे सप्रथाः सप्रथा उत सप्रथा इति सप्रथाः उदस्थात् अस्तादृशात् दृषद्वासाः वासो बिभ्राति बिभ्राति शुक्रम् शुक्रमश्वैत् अश्वैदित्यश्वैत् हिरण्यवर्णा सुदृशे एकसन्द्रक हिरण्यवर्णेति हिरण्यवर्णा सुदृशे एकसन्द्रक गवाम् सुदृशे एकसन्द्रगते सुदृशे एकसन्द्रक गवाम् माता माता नेत्री नेत्यह्नाम् अह्नामरोचि अरोचीत्यहरोचि देवानां चक्षुः चक्षुः सुभगा सुभगा वहन्ति सुभगेते सुभगा वहन्ति श्वेतं श्वेतं नयन्ति नयन्ति सुदृशे एकमश्वम् सुदृशे एकमिति सुदृशे एकम् अश्वमित्यश्वम् उषा आदर्शि अदर्शि रश्मिभिः रश्मिभिर्व्यक्ता रश्मिभिर्दे रश्मिभिः व्यक्ता चित्रामाघा या अक्ते दिवि अक्ता चित्रामाघा विश्वम् चित्रमघेते चित्रामाघा विश्ववनो अनुप्रभूता प्रभूते दिप्रभूता अन्ति वामा दूरे अन्ति वामेत्यन्ति वामा दूरे अमित्रम् अमित्रामुच्छा उच्छोर्वीम् उर्वीम् गव्योतिमभायम् अभायम् कृधीनः नयतेनः यावयद्वेषः जपजति जपजा द्वेष आभार आभार भरावसूनि वसूनि चोदय राधाः राधो गृणते गृणते माघोनि मघोनीतिः मघोनि अस्मे श्रेष्ठेभिः अस्मे इत्यस्मे श्रेष्ठेभिर्भानुभिः भानुभिर्मे भानुभिरते भानुभिः विभाहि बाह्युषाः उषो देवी देवि प्रतिरन्ति प्रतिरन्ति नः प्रतिरन्ति प्रतिरन्ति न आयुः आयुरित्यायुः इषञ्च च नः नो दधाति दधाति विश्ववारे विश्ववारे गोमात् विश्ववारयते विश्ववारे गोमतस्वाहवत् गोमदति गोमहत् अश्वावद्रथावत् अश्ववदित्यश्ववत् रथावच्च रथावदति रथवत् च राधाः राध इति राधाः याम् त्वादिवः दिवो दुहितः दुहितर्वर्धयन्ति वर्धयन्त्युषाः उषः सुजाते सुजाते मतिभिः सुजातगिते सुजाते मतभिर्वतिष्ठाः मतिभिरते मतिभिः वसिष्ठा इति वसिष्ठाः सास्मासु अस्मासु धाः धारयिम् रयिम् ऋष्वम् बृहन्तम् बृहन्तं यूयम् यूयम् वादस्वस्तिभिः सदा नः प्रतीकेतवाः केतवः प्रथमाः प्रथमा अदृश्रन्नोर्ध्वाः ऊर्ध्वा अस्याः अस्या अञ्जयाः अञ्जयो वे विश्रायन्ते सृजन्त यतः सृजन्ते उषो अर्वाचा बृहता बृहता रथेन ज्योतिष्मता वामम् वाममस्मभ्यम् अस्मभ्यम् वक्षे वक्षेते वक्षे प्रदेशे सीमग्निः अग्निर्जारते जरते समिद्धः प्रति समिद्ध यदिसाम् युद्धः प्रति विप्रासो मतिभिः मतभिर्गृणन्ताः मतभिरते मतिभिः गृणन्तयते गणन्ताः उषायाति याति ज्योतिषा बाधमाना विश्वा तमांसि दुरिते यथा अबा देवीति देवी एतावुत्याः प्रत्यादृश्रन् अरिष्टन् पुरस्तात् ज्योतिः ज्योतिर्यच्छन्तीः यच्छन्ति ऋषसाः उषसो विभातीः विभातीः अजेजनन् सूर्यम् यज्ञम् यज्ञमग्निम् अग्निमापाचीनम् तमाः तमो अगादुष्टम् अजुष्टमित्यजुष्टम् अचेत् दिवः दिवो दुहिता मघोनी विश्वे पश्यन्त्युषसम्
उषसं विभाति विभातेमिते विभाते आस्थाद्रथं स्वधया युज्यमानमायम् आयम् यमश्वासः अश्वासः सुयुजाः सुयुजो वहन्ति सुयुजयते सुयुजाः वहन्तीति वहन्ति प्रतित्वा अद्य सुमनासः सुमनासो बुधन्त सुमनासगिते सुमनासः बुधन्तास्माकासः अस्माकासो मघवानः मघवानो वयम् मघवानगिते मघवानः वयम् च चेति च तिल्विलायुध्वमुषसः उषसो विभातीः विभातेर्योऽयम् विभातेर्दे विभातेः योऽयम् पादस्वस्तिभिः सदानः यो उषावः पथ्या जनानाम् पञ्चक्षितीः क्षितेर्मानुषेः मानुषेर्बोधयन्ते बोधयन्ते ते बोधयन्ते सुसन्दृग्भिरुक्षभिः सुसन्दृग्भिर्ते सुसन्दृग्भिः उक्षभिर्भाणम् उक्षभिरित्युक्षभिः भाणमश्रेत् अश्रेद्वि विसूर्याः सूर्यो रोदसी रोदसी चक्षसा रोदसी रोदसी चक्षसा वः आवृत्य आवः व्यञ्जते अञ्जते दिवः दिवो अन्तेषु अन्तेष्वक्तून् अक्तून्विषाः विशो न युक्ताः युक्ता उषसाः उषसो यतन्ते यतन्त इति यतन्ते सन्ते ते गावाः तावस्तमाः तम आवर्तयन्ति आवर्तयन्ति वर्तयन्ति ज्योतिः ज्योतिर्यच्छन्ति यच्छन्ति सविते वा बाहु सविते वेति सविता इव बाहु इति बाहु अभोदुषाः उषा इन्द्रहतमा इन्द्रातमा मघोणी इन्द्रातमेदेन्द्रतमा मघोण्यजेजनत् अजेजनत् सुविताय सुविता च श्रवांसि श्रवांसि दिश्रवांसि विदिवः दिवो देवी देवी दुहिता दुहिता दधाति ददात्यङ्गीरस्तमा अङ्गीरस्तमा सुकृते अङ्गीरस्तमेत्यङ्गीरः तमा सुकृते वसूनि सुकृत इति सुकृते वसूनीति वसूनि तावादुषः उषो राधाः राधो अस्मभ्यम् रास्व रास्वजावहत् यावत् स्तोत्रभ्यो अराधः स्तोत्रभ्यैः स्तोत्रभ्यः अराधो गृणानेते गृणाना यान् त्वा जज्ञः जग्निर्वृषभस्य वृषभस्यारवेण रवेण विदृढस्य दृढस्य दुराः दुरो अद्रेः और्णोरित्यौर्णोः देवम् देवम् राधासे देवम् देवमिति देवम् देवम् राधासे चोदयन्ति चोदयन्त्यस्मद्याग अस्मद्यक् सोनुता ईरयन्ते ईरयन्ते तीरयन्ते युच्छन्ते नः युच्छन्ते देवि उच्छन्ते नः सनये धियाः धियो ओधाः धायूयम् यूयम् पादस्वस्तिभिः सदानः स्तोमेभिरुषतम् उषतम् वसिष्ठाः वसिष्ठा गीर्भिर्विप्रासः गीर्भिर्ते गेहेभ्यः विप्रास प्रथमाः प्रथमा अबुध्रन्नित्याबुध्रन् विवर्तयन्ते मृजासि वर्तयन्ते विते विवर्तयन्ते रजासि समन्ते रजासि इति रजसि समन्ते आविष्कृण्वते समन्ते इति साम् अन्ते आविष्कृण्वते भुवानानि आविष्कृण्वतेमित्य आविः कृण्वते भुवानानि विश्वेति विश्वा येषा स्यानव्यम् नव्यवायोः आयुर्दधाना गूढ्भितमाः तमो ज्योतिषोषाः उषा अबोधीत्यबोधि अग्रहयेति येति युवतिरह्रहजाना प्राचीकितत् अचिकितत् सूर्य यज्ञमग्निम् अग्निमित्यग्निम् अश्वावतीर्गोमातीर्न उषासो वीरवते सदामुच्छन्तु भद्राः धृतन्दुहाना विश्वतः प्रपीता यूयम् पादस्वस्तिभिः सदानः हरिः ओम् इति पञ्चमाष्टके पञ्चमोऽध्यायः। ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ.
ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றுதான் இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும், ஸ்தாபனங்களிலும், மட்டங்களிலும், மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து, வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.